सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। कश्चन ग्रामः आसीत्। तस्मिन् ग्रामे एकः लघुः परिवारः आसीत्। माता, पिता, 8 वर्षीया पुत्री, 4 वर्षीयः पुत्रः च इति 4 तत्र आनन्देन आसन्। परन्तु कदाचित् पुत्रः केनचित् मस्तिष्करोगेण पीडितः अभवत्। अनेकविधः उपचारः कृतः चेदपि सः स्वस्थः न जातः। एकस्यां रात्रौ पुत्री तदा एव शयनं कृतवती आसीत्। इतोपि तस्याः निद्रा न आगता आसीत्। तदा सा पार्श्वप्रकोष्ठे मातापित्रोः वार्तालापं श्रुतवती। पिता अत्यन्तं दुःखेन मातरं वदन् आसीत्, शस्त्रक्रियया केवलं पुत्रस्य प्राणरक्षणं भवितुम् अर्हति, परन्तु तन्निमित्तं प्रभूतं धनम् आवश्यकम्। ग्रामे सर्वत्र ऋणं कृतवान् अस्मि। पुनः कुतश्चिदपि इदानीं ऋणप्राप्तिः न शक्यते। अधुना कोऽपि चमत्कारः एव आवयोः पुत्रस्य प्राणरक्षणं कर्तुं शक्नोति इति। तत् श्रुत्वा माता रोदनम् आरब्धवती। मातापित्रोः सम्भाषणं श्रुत्वा पुत्री झटिति शयनात् उत्थितवती। तया बहुकालात् एकस्मिन् करण्डके कानिचन नाणकानि सङ्गृहीतानि आसन्। सा तानि भूमौ स्थापयित्वा गणितवती। ततः तानि स्वीकृत्य शनैः गृहात् बहिः निर्गतवती। गृहात् नातिदूरे कश्चन औषधापणः आसीत्। बालिका तत्र गतवती। आपणिकस्य पुरतः नाणकानि स्थापितवती च। आपणिकः पृष्टवान्, बालिके, किम् इच्छति भवती? मम अनुजस्य कृते चमत्कारं कर्तुम् इच्छामि। सः रोगपीडितः अस्ति, बालिका उक्तवती। क्षम्यतु, अहं सम्यक् न ज्ञातवान्, आपणिकः अवदत्। सा स्पष्टीकरणं कुर्वती उक्तवती, मम अनुजः 4 वर्षीयः अस्ति। तस्य नाम अण्ड्रू। तस्य मस्तिष्के अर्बुदरोगः वर्धमानः अस्ति। मम तातः वदति यत् अधुना चमत्कारेण एव तस्य प्राणरक्षणं शक्यम् इति। तस्य चमत्कारस्य किं मूल्यम् इति। हन्त, परन्तु अत्र चमत्कारस्य विक्रयणं न कुर्मः। क्षम्यतु, आपणिकः उक्तवान्। बालिका अनुरोधपूर्वकं पुनः उक्तवती, भोः, मम समीपे धनं नास्ति इति मत्वा तथा वदति वा भवान्? यदि एतावत् धनं न पर्याप्तं तर्हि अधिकम् अपि आनेतुं प्रयत्नं करोमि। तस्मिन् समये आपणे अन्यः कश्चन स्थितवान् आसीत्। सः उत्तमं वेशभूषादिकं धृतवान् आसीत्। बालिकायाः वचनं श्रुत्वा सः तस्याः समीपं गत्वा पृष्टवान्, वत्से, कः चमत्कारः आवश्यकः भवत्याः अनुजस्य कृते इति। तत् अहं न जानामि,
साश्रुनयना सा उक्तवती, सः रुग्णः अस्ति, तस्य शस्त्रक्रिया कारणीया, किन्तु तदर्थं पितुः समीपे पर्याप्तं धनं नास्ति, अतः मया सञ्चितं धनं गृहीत्वा आगता अस्मि। कियत् धनम् अस्ति भवत्याः समीपे? 11 सेन्स् अधिक $मितं। ततोऽधिकम् आवश्यकं भवति चेत् तदपि दातुं प्रयत्नं करोमि। अहो आश्चर्यं, तेन उक्तं। कोऽयं संयोगः? 11 सेन्स् अधिक $मितम् एतदेव भवत्याः अनुजस्य कृते अपेक्षितस्य चमत्कारस्य यथायथं मूल्यम्। ततः बालिकायाः हस्तं गृहीत्वा सः अवदत्, चलाव भवत्याः गृहम्, अहं पश्यामि भवत्याः अनुजम्, चमत्कारस्य किमपि प्रयोजनं भवति वा इत्यपि पश्यामि। सः आसीत् विख्यातः मस्तिष्क शल्यक्रियाविशारदः डॉक्टर कार्ल्टन् आर्म्स्ट्राङ्गः। शीघ्रमेव सः विना शुल्कं बालस्य शस्त्रक्रियां कृत्वा तस्य प्राणान् रक्षितवान्। एंड्रू स्वस्थः सन् गृहं प्रत्यागतः। माता उक्तवती, सत्यं, चमत्कारः एव। किं मूल्यम् अस्य चमत्कारस्य? बालिका हसितवती। इदानीं तया ज्ञातमासीत् चमत्कारस्य मूल्यं। तच्च 11 सेन्स् अधिक $मितं धनं स्वस्य निष्ठा चेति इति।